अथ द्विचत्वारिंशोऽध्यायः श्रीशुक उवाच अथ व्रजन् राजपथेन माधवः स्त्रियं गृहीताङ्गविलेपभाजनां विलोक्य कुब्जां युवतीं वराननां पप्रच्छयान्तीं प्रहसन् रसप्रदः का त्वं वरोर्वेतदुहानुलेपनं कस्याङ्गने वा कथयस्व साधुनः देहावयोरङ्गविलेपमुत्तमं श्रेयस्ततस्ते न चिराद्भविष्यति सैरन्ध्र्युवाच दास्यस्म्यहं सुन्दरकंससम्मता त्रिवक्रनामायनुलेपकर्मणि मदभावितं भोजपतेरतिप्रियं विना युवां कोऽन्यतमस्तदर्हति रूपपेशलमाधुर्य हसितालापवीक्षिते धर्षितात्मा ददौ साद्रम् उभयोरनुलेपनं ततस्तावङ्गरागेण स्वपर्णेतरशोभिना सम्प्राप्तपरभागेन शुशुभातेऽनुरञ्जितौ प्रसन्नो भगवान् कुब्जां त्रिवक्त्रां रुचिराननां ऋज्वीं कर्तुं मनश्चक्रे दर्शयन् दर्शने फलम् पद्भ्यामाक्रम्य प्रपदे द्वयङ्गुल्युत्तानपाणिना प्रगृह्य चुबुके ध्यात्मा मुदनी न मदच्युतः सा तदर्जु समानाङ्गी बृहच्छोणीपयोधरा मुकुन्दस्पर्शनात् सद्यो बभूव प्रमदोत्तमा ततो रूपगुणौदार्य सम्पन्ना प्राह केशवम् उत्तरीयान्तमाकृष्य स्मयन्ति जातहृच्छया एहि वीरगृहं यामो न त्वां त्यक्तुमिहोत्सहे त्वयोन्मथितचित्तायाः प्रसीद पुरुषर्षभ एवं स्त्रिया याच्यमानः कृष्णो रामस्य पश्यतः मुखं वीक्षानुगानां च प्रहसंस्तामुवाचः एष्यामि ते गृहं शुभ्रुः पुंसामाधिविकर्षणं साधितार्थो गृहाणां नः पान्थानां त्वं परायणम् विसृज्यमाप्या वाण्या ताम्रजन्मार्गे वणिक्पथे नानोपायनताम्बूल स्त्रगन्धे साग्रजोर्चितः तद्दर्शनस्मरक्षोभा दात्मानन्नाभिदं श्रियः विस्त्रस्तवासः कबर वलयालेख्यमूर्तयः ततः पौरान् पृच्छमानो धनुषः स्थानमच्युतः तस्मिन् प्रविष्टो ददृशे धनुरेन्द्रमिवाद्भुतम् पुरुषैर्बहुभिर्गुप्तम् अर्चितं परमर्थिमत् वार्यमाणोऽन्यभिः कृष्णः प्रसह्य धनुराददे करेण वामेन सलीलमुद्धृतम् सज्जं च कृत्वा निमिषेण पश्यताम् नृणां विकृष्य प्रबभञ्जमध्यत यथेक्षुदण्डं मदकर्युरुक्रमः धनुषो भज्यमानस्य शब्दः खं रोदसी दिशः पूरयामासयं श्रुत्वा कंसस्त्रासमुपागमात् तद्रक्षिणः सानुचराः कुपिता आततायिनः गृहीतूकामा आव भ्रुर्गृह्यतां बध्यतामिति अथ तान् दुर्भिपायान् विलोक्य बलकेशवौ क्रुद्धो धन्वन् आदाय शकलेतांश्च जघ्नतुः
बलं च कंस प्रहितं हत्वा शाला मुखा ततः निष्क्रम्याचे रतुर्हृष्टौ निरीक्ष पुरुसंपदः तयोस्तद्भुतं वीर्यं निशाम्य पुरवासिनः तेजः प्रागल्भ्यं रूपं च मे निरे विबुधोत्तमौ तयोर्विचरतो स्वैरम् आदित्योस्तमुपेयिवान् कृष्णरामो भृतौ गोपहे पुरा छकटमीयतुः गोप्यो मुकुन्द विगमे विरहातुराय आशा सता शिशरिता मधुपुर्य भुवन् सम्पश्यतां पुरुषभूषणगात्रलक्ष्मीं हे त्वैतरानुभजतश्च कमे यनं श्री अवनिक्ताङ्घ्रियुगलौ भुक्त्वा क्षीरोपसेचनम् उषतुस्तां सुखं रात्रिं ज्ञात्वा कंसचिकीर्षितम् कंसस्तु धनुषो भङ्गं रक्षिणां स्वबलस्य च वधं निशम्य गोविन्द रामविक्रीडितं परं दीर्घप्रजागरो भीतो दुर्निमित्तानि दुर्मतिः बहुन्यचष्टोभयथा मृत्योर्दौत्यकराणि च अदर्शनं स्वशिरसः प्रतिरूपे च सत्यपि असत्यपि द्वितीये च द्वैरूप्यं ज्योतिषां तथा छिद्रप्रतीतिश्छायायां प्राणघोषानुपश्रुतिः स्वर्णप्रतीतिर्वक्षेषु स्वपदानामदर्शनं स्वप्ने प्रेतपरिस्वङ्गः खरयानं विषादनं यायान्न लदमाल्येकस्तैलाभ्यक्तो दिगम्बरः अन्यानि चेत्थं भूतानि स्वप्नजागरितानि च पश्यन्मरणसन्त्रस्तो निद्रां लेभेन चिन्तया व्युष्टायां निशिकोरप्य सूर्ये चाध्यः समुत्थिते कारयामास वैकंस मल्लक्रीडामहोत्सवम् आनरचुः पुरुषारङ्गम् तूर्यभैर्यश्च जघ्निरे मञ्चाश्चालङ्कृतः स्रग्भिः पताका चेलतोरणे तेषु पौरा जानपदा ब्रह्मक्षत्रपुरोगमाः यथोपजोषं विभुषो राजानश्च कृतासनाः कंसः परिभृतो मात्यै राजमञ्च उपाविशत् मण्डलेश्वरमध्यस्थो हृदयेन विदूयता वाद्यमानेषु तूर्येषु मल्लताल्लोत्तरेषु च मल्लः स्वलङ्कृता दृप्ताः सोपाध्यायः समाविशन् चाणूरो मुष्टिकः कूटः शलस्थो शल एव च त आसे दुरुपस्थानं वल्गुवाद्यप्रहर्षिता नन्दगोपादयो गोपा भोजराजसमाहुता निवेदितोपायनास्ते एकस्मिन् मञ्च आविशन् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे मल्लरङ्गोपवर्णनं नाम द्विचत्वारिंशोऽध्यायः अथ त्रिचत्वारिंशोऽध्यायः श्रीशुक उवाच अथ कृष्णश्च रामश्च कृतशौचौ परन्तप मल्लदुन्दुभिनिर्घोषं श्रुत्वा द्रष्टुमुपेयतुः रङ्गद्वारं समासाद्य तस्मिन्नागमवस्थितम् अपश्यत् कुवलया पीडं
कृष्णं बाप्पश्च प्रचोदितं बद्ध्वा परिकरं शौरिः समूह्य कुटिलालकान्।